अथ श्री यमराज स्तोत्रम्। ऋषिपुत्र उवाच। त्वं धाता च विधाता च श्राद्धे चैव हि दृश्यसे। पितॄणां परमो देवः चतुष्पाद नमोऽस्तु ते। कालज्ञश्च कृतज्ञश्च सत्यवादी दृढव्रतः। प्रेतनाथ महाभाग धर्मराज नमोऽस्तु ते। कर्तारायिता चैव भूतभव्य भवत्प्रभो। पावको मोहनश्चैव संक्षेपो विस्तरस्तथा। दण्डपाणे विरूपाक्ष पाशहस्त नमोऽस्तु ते। आदित्यसदृशाकार सर्वजीवहर प्रभो। कृष्णवर्ण दुराधर्ष तैलरूप नमोऽस्तु ते। मार्तण्ड सदृश श्रीमान् मार्तण्ड समतेजसा। हव्यकव्यवह त्वं हि प्रभविष्णो नमोऽस्तु ते। पापहन्ता व्रती श्राद्धे नित्ययुक्तो महातपः। एकदृग् बहुदृग् भूत्वा कालमृत्यो नमोऽस्तु ते। क्वचिदण्डे क्वचिमुण्डे क्वचित् कालो दुरासदः। क्वचित् बालः क्वचित् वृद्धः क्वचित् रौद्र नमोऽस्तु ते। त्वया विराजितो लोकः शासता धर्महेतनु। प्रत्यक्षं दृश्यते देव त्वदीना न च सिध्यते। देवानां परमं दैव तपसां परमं तपः। जपानां परमं जप्यं त्वक्तः चान्यो न दृश्यते। ऋषयो वा ततः क्रुद्ध्वा हतबन्धुसुहृज्जनः। पतिव्रतास्तु या नार्यो दुःखिता तपसि स्थिता। नक्त्वा सक्ता इह स्थानात् पातनाय कदाचन। तस्मात्त्वं सर्वदेवेषु एको धर्मभूताम्बरः। कृतज्ञः सत्यवादी च सर्वभूतहिते रतः। इति यमस्तोत्रम्। अथ श्री यमाष्टकम्। सावित्री उवाच। तपसा धर्ममाराध्य पुष्करे भास्करः पुरा। धर्मं सूर्यसुतं प्राप धर्मराजं नमाम्यहम्। समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः। अतो यन्नाम समनम् इतिं तं प्रणमाम्यहम्। येतान्तश्च कृतो विश्वे सर्वेषां जीविनां परं। कामानुरूपं कालेनं तं कृतान्तं नमाम्यहम्। बिभर्ति दण्डदण्डाय पापिनां शुद्धिहेतवे। नमामि तं दण्डधरं यः शास्ता सर्वजीविनां। विश्वं च कलयत्वेव यः सर्वेषु च सन्ततम्। अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम्। तपस्वी ब्रह्मनिष्ठो यः संयमी संजितेन्द्रियः। जीवानां कर्मफलदं तं यमं प्रणमाम्यहम्। स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत्। पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम्। यज्जन्म ब्रह्मणोऽर्षेण ज्वलन्तं ब्रह्म तेजसा। यो ध्यायति परं ब्रह्म तमीशं प्रणमाम्यहम्। इत्युक्ता सा च सावित्री प्रणनाम यमं मुने। यमस्तां शक्तिभजनं कर्मपाकमुवाचः। इदं यमष्टकं नित्यं प्रातरुत्थाय यः पठेत्। यमातस्य भयं नास्ति सर्वपापात् प्रमुच्यते। महापापी यदि पठेत् नित्यं भक्तिसमन्वितः। यमः करोति संशुद्धं कायव्यूहेन निश्चितम्। अथ श्री
नरकोत्तारणस्तोत्रम्। ॐ नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। नारायणं जगद्बीजं पुराणं पुरुषोत्तमं परिपृच्छते धर्मात्मा पाण्डुपुत्रो युधिष्ठिरः। श्रीयुधिष्ठिर उवाच किं जपन् पुरुषो मुञ्चे यं लोकैकशासनात् तन्मे कथय तत्त्वेन भक्तस्य तव केशव। श्रीभगवानुवाच शृणुराजन्महाबाहो धर्मात्मन् पाण्डुनन्दन अहं ते कथयिष्यामि नरकोत्तारणं महत्। ओंकारात्मन्नमस्तेस्तु ऋग्यजुःसामरूपिणे यज्ञात्मने नमस्तेस्तु सर्वशास्त्रात्मने नमः। भूतभव्यजगन्नाथ सर्वभूतजगत्पते नमस्ते सर्वलोकेश महापुरुषपूर्वज। नमो मत्स्याय कूर्माय मूलप्रकृतये नमः। नमो यज्ञवराहाय नरसिंहाय वै नमः। त्रिविक्रमाय रामाय वैकुण्ठाय नराय च नमस्ते स्वमुखायापि कूटस्थायाक्षराय च अनन्तायाच्युतायापि जामदग्न्याय वै नमः। मधुकैटभनाशाय शङ्कराय नमो नमः। रामाय विश्वरूपाय वासुदेवाय वै नमः। पीताम्बराय देवाय युगवर्णाय वै नमः। स्थित्युत्पत्तिविनाशानां हेतुरूपाय वै नमः। ब्रह्मणे वायुरूपाय रुद्ररूपाय वै नमः। धनदेशस्वरूपाय मोक्षरूपाय वै नमः। सोमाय सूर्यरूपाय हविर्गन्धाय वै नमः। परमेश्वररूपाय नमः। श्रीवत्सधारिणे बिभ्रत्सरस्वतीं वक्रे सर्वज्ञोऽसि नमोऽस्तु ते। लक्ष्मीप्रियाय देवाय यतसि श्यामरूपिणे प्रसीद मम दीनस्य भक्तियुक्तस्य माधव। रौरवानरकाद्योरात् पाहि मां गरुडध्वज। असिपत्रवनात् पाहि शङ्खचक्रगदाधर। कुम्भिपाकान्महादेव पाहि मां शरणागतम्। अविचेहकालसूत्राच्च पाहि मां दुःखनाशनम्। शुच्यागारादम्बरीशा पाहि मां मधुसूदन। अश्रिकेशास्थिवाहिन्या वैतरण्याश्चतुर्भुज पाहि मां कर्मसाक्षि त्वं शरणागतवत्सल। इच्छुपीडनकैर्यन्त्रे पीड्यन्ते यत्र मानवाः। देशात्मा जगन्नाथ पाहि मां भक्तवत्सल। तप्तवालुकदेशश्च सल्मल्यायामवल्लितः तदृशात् पुण्डरीकाक्ष पाहि मां करुणानिधे। क्रकचर्यत्र पाट्यन्ते मानुषा देवदारुतः तेभ्योऽपि रक्ष मां हंस शरणागतवत्सल। सारमेयश्च खाद्यन्ते यामे वर्त्यनिमानवः। महाभायत्प्रभो तस्मात् केशव क्लेशनाशन। अन्ये च नरकाघोरा यमलोके प्रतिष्ठिताः तेभ्योऽपि रक्ष मां हंस नमस्तेस्तु सहस्रशः। तिर्यग्योनिगतस्यापि भक्तिर्मे तव केशव।
अचला स्याद्यथा कृष्ण तथा कुरु वरप्रद बहुबाहुरुपादस्त्वं बहुकर्णाक्षिशिर्वशान् सर्वतो रक्ष मां हंस सर्वात्मन् सर्वतोमुख नमस्ते देवदेवेश यथा पाश्चखिलं जगत् स्थितो तथा समस्तेभ्यो दोषेभ्यो मां समुद्वरः कृष्णाच्युतं हृषीकेश सर्वभूतेश केशव महात्मन् पाहि मां भक्तं वासुदेव नमोऽस्तु ते इति स्तवन्नरो राजन् सदा नारायणं प्रभुं यमलोकं न पश्येच्च नरकं च कुतः पुनः स्मरन्नपि सदा मर्त्यः शृण्वन्नपि युधिष्ठिरः महापातकजैर्घोरे मुच्यते सर्वकिल्बिषैः आयुरारोग्यमैश्वर्यं श्रियं मेधां तथा बलं प्राप्नोति च पठन्नित्यं तद्विशोः परमं पदम् भयकान्तारदुर्गेषु तथा संसारसागरात् सत्यं सन्तरते मर्त्यः स्तवस्याप्यनुकीर्तनात् अन्ते सायुज्यमाप्नोति तद्विशोः परमं पदम् ऋषिपुत्र उवाच त्वं धाता च विधाता च श्राद्धे चैव हि दृश्यसे पितॄणां परमो देवः चतुष्पाद नमोऽस्तु ते कालज्ञश्च कृतज्ञश्च सत्यवादी दृढव्रतः प्रेतनाथ महाभाग धर्मराज नमोऽस्तु ते कर्ता राययिता चैव भूतभव्य भवत्प्रभो पावको मोहनश्चैव संक्षेपो विस्तरस्तथा दण्डपाणे विरूपाक्ष पाशहस्त नमोऽस्तु ते आदित्यसदृशाकार सर्वजीवहर प्रभो कृष्णवर्णदुराधर्ष तैलरूप नमोऽस्तु ते मार्तण्डसदृश श्रीमान् मार्तण्डसमतेजसा हव्यकव्यवः त्वं हि प्रभविष्णो नमोऽस्तु ते पापहन्ता व्रती श्राद्धे नित्ययुक्तो महातपः एकदृग्बहुदृग् भूत्वा कालमृत्यो नमोऽस्तु ते क्वचिदण्डे क्वचिमुण्डे क्वचित् कालो दुरासदः क्वचित् बालः क्वचित् वृद्धः क्वचित् रौद्र नमोऽस्तु ते त्वया विराजितो लोकः शासता धर्महेतनु प्रत्यक्षं दृश्यते देव त्वदीना न च सिद्ध्यते देवानां परमं दैव तपसां परमं तपः जपानां परमं जप्यं त्वक्तः चान्यो न दृश्यते ऋषयो वा ततः क्रुद्ध्वा हतबन्धुसुहृज्जनः पतिव्रतास्तु या नार्यो दुःखिता तपसि स्थिता नक्त्वा सक्ता इह स्थानात् पातनाय कदाचन तस्मान् त्वं सर्वदेवेषु एको धर्मभूताम्बरः कृतज्ञः सत्यवादी च सर्वभूतहिते रतः इति यमस्तोत्रम् अथ श्री यमाष्टकम् सावित्री उवाच तपसा धर्ममाराध्य पुष्करे भास्करः पुरा धर्मं सूर्यसुतं प्राप धर्मराजं नमाम्यहं समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः अतो यन्नाम समनम् इतिं तं प्रणमाम्यहं येतान्तश्च कृतो विश्वे सर्वेषां जीविनां परं कामानुरूपं कालेनं तं कृतान्तं नमाम्यहं बिभर्ति दण्डदण्डाय
पापिनां शुद्धिहेतवे नमामि तं दण्डधरं यः शास्ता सर्वजीविनां विश्वं च कलयत्वेव यः सर्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम् तपस्वी ब्रह्मनिष्ठो यः संयमी संजितेन्द्रियः जीवानां कर्मफलदं तं यमं प्रणमाम्यहम् स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यज्जन्म ब्रह्मणोऽर्षेण ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परं ब्रह्म तमीशं प्रणमाम्यहम् इत्युक्ता सा च सावित्री प्रणनाम यमं मुने यमस्तां शक्तिभजनं कर्मपाकमुवाचः इदं यमष्टकं नित्यं प्रातरुत्थाय यः पठेत् यमातस्य भयं नास्ति सर्वपापात् प्रमुच्यते महापापी यदि पठेत् नित्यं भक्तिसमन्वितः यमः करोति संशुद्धं कायव्यूहेन निश्चितम्। अथ श्री नरकोत्तारणस्तोत्रम्। ॐ नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। नारायणं जगद्बीजं पुराणं पुरुषोत्तमं परिपृच्छति धर्मात्मा पाण्डुपुत्रो युधिष्ठिरः। श्रीयुधिष्ठिर उवाच किं जपन् पुरुषो मुञ्चे यं लोकैकशासनात् तन्मे कथय तत्त्वेन भक्तस्य तव केशव। श्रीभगवानुवाच शृणुराजन् महाबाहो धर्मात्मन् पाण्डुनन्दन अहं ते कथयिष्यामि नरकोत्तारणं महत्। ओंकारात्मन्नमस्तेस्तु ऋग्यजुःसामरूपिणे यज्ञात्मने नमस्तेस्तु सर्वशास्त्रात्मने नमः। भूतभव्यजगन्नाथ सर्वभूतजगत्पते नमस्ते सर्वलोकेश महापुरुषपूर्वज। नमो मत्स्याय कूर्माय मूलप्रकृतये नमः। नमो यज्ञवराहाय नरसिंहाय वै नमः। त्रिविक्रमाय रामाय वैकुण्ठाय नराय च नमस्ते स्वमुखायापि कूटस्थायाक्षराय च अनन्तायाच्युतायापि जामदग्न्याय वै नमः। मधुकैटभनाशाय शङ्कराय नमो नमः। रामाय विश्वरूपाय वासुदेवाय वै नमः। पीताम्बराय देवाय युगवर्णाय वै नमः। स्थित्युत्पत्तिविनाशानां हेतुरूपाय वै नमः। ब्रह्मणे वायुरूपाय रुद्ररूपाय वै नमः। धनदेशस्वरूपाय मोक्षरूपाय वै नमः। सोमाय सूर्यरूपाय हविर्गन्धाय वै नमः। परमेश्वररूपाय नमः। श्रीवत्सधारिणे बिभ्रत्सरस्वतीं वक्रे सर्वज्ञोऽसि नमोऽस्तु ते। लक्ष्मीप्रियाय देवाय यतसि श्यामरूपिणे प्रसीद मम दीनस्य भक्तियुक्तस्य माधव। रौरवानरकाद्योरात् पाहि मां गरुडध्वज। असिपत्रवनात् पाहि शङ्खचक्रगदाधर। कुम्भिपाकान् महादेव पाहि मां शरणागतम्।
अविचेः कालसूत्राच्च पाहि मां दुःखनाशनम् शुच्यागारादम्बरीषा पाहि मां मधुसूदन अश्रिकेशास्थिवाहिन्या वैतरण्याश्चतुर्भुज पाहि मां कर्मसाक्षी त्वं शरणागतवत्सल इच्छुपीडनकैर्यन्त्रे पीड्यन्ते यत्र मानवाः देशात्मा जगन्नाथ पाहि मां भक्तवत्सल तप्तवालुकदेशश्च सल्मल्यायामवल्लितः तदृशात् पुण्डरीकाक्ष पाहि मां करुणानिधे क्रकचर्यत्र पाट्यन्ते मानुषा देवदारुतः तेभ्योऽपि रक्ष मां हंस शरणागतवत्सल सारमेयश्च खाद्यन्ते यामे वर्त्यनिमानवः महाभायत्प्रभो तस्मात् केशव क्लेशनाशन अन्ये च नरकाघोरा यमलोके प्रतिष्ठिताः तेभ्योऽपि रक्ष मां हंस नमस्तेस्तु सहस्रशः तिर्यग्योनिगतस्यापि भक्तिर्मे तव केशव अचला स्याद्यथा कृष्ण तथा कुरु वरप्रद बहुबाहुरुपादस्त्वं बहुकर्णाक्षिशिर्वशान् सर्वतो रक्ष मां हंस सर्वात्मन् सर्वतोमुख नमस्ते देवदेवेश यथा पाश्चखिलं जगत् स्थितो तथा समस्तेभ्यो दोषेभ्यो मां समुद्वरः कृष्णाच्युतं हृषीकेश सर्वभूतेश केशव महात्मन् पाहि मां भक्तं वासुदेव नमोऽस्तु ते इति स्तवन्नरो राजन् सदा नारायणं प्रभुं यमलोकं न पश्येच्च नरकं च कुतः पुनः स्मरन्नपि सदा मर्त्यः शृण्वन्नपि युधिष्ठिरः महापातकजैर्घोरे मुच्यते सर्वकिल्बिषैः आयुरारोग्यमैश्वर्यं श्रियं मेधां तथा बलं प्राप्नोति च पठन्नित्यं तद्विशोः परमं पदम् भयकान्तारदुर्गेषु तथा संसारसागरात् सत्यं सन्तरते मर्त्यः स्तवस्याप्यनुकीर्तनात् अन्ते सायुज्यमाप्नोति तद्विशोः परमं पदम् ऋषिपुत्र उवाच त्वं धाता च विधाता च श्राद्धे चैव हि दृश्यसे पितॄणां परमो देवः चतुष्पादनमोऽस्तु ते कालज्ञश्च कृतज्ञश्च सत्यवादी दृढव्रतः प्रेतनाथ महाभाग धर्मराज नमोऽस्तु ते कर्तारायिता चैव भूतभव्यभवत्प्रभो पावको मोहनश्चैव संक्षेपो विस्तरस्तथा दण्डपाणे विरूपाक्ष पाशहस्त नमोऽस्तु ते आदित्यसदृशाकार सर्वजीवहर प्रभो कृष्णवर्णदुराधर्ष तैलरूप नमोऽस्तु ते मार्तण्डसदृश श्रीमान् मार्तण्डसमतेजसा हव्यकव्यवः त्वं हि प्रभविष्णो नमोऽस्तु ते पापहन्ता व्रती श्राद्धे नित्ययुक्तो महातपः एकदृग्बहुदृग् भूत्वा कालमृत्यो नमोऽस्तु ते क्वचिदण्डे क्वचिमुण्डे क्वचित् कालो दुरासदः क्वचित् बालः क्वचित् वृद्धः क्वचित् रौद्र नमोऽस्तु ते त्वया विराजितो लोकः शासता धर्महेतनु प्रत्यक्षं दृश्यते देव
त्वदीना न च सिद्ध्यति। देवानां परमं दैव तपसां परमं तपः जपानां परमं जप्यं त्वक्तः चान्यो न दृश्यते। ऋषयो वा ततः क्रुद्ध्वा हतबन्धुसुहृज्जनः पतिव्रतास्तु या नार्यो दुःखिता तपसि स्थिता नक्त्वा सक्ता इह स्थानात् पातनाय कदाचन। तस्मान्त्वं सर्वदेवेषु एको धर्मभूताम्बरः कृतज्ञः सत्यवादी च सर्वभूतहिते रतः। इति यमस्तोत्रम्। अथ श्री यमाष्टकम्। सावित्री उवाच तपसा धर्ममाराध्य पुष्करे भास्करः पुरा धर्मं सूर्यसुतं प्राप धर्मराजं नमाम्यहम्। समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः अतो यन्नाम समनम् इतिं तं प्रणमाम्यहम्। येतान्तश्च कृतो विश्वे सर्वेषां जीविनां परं कामानुरूपं कालेनं तं कृतान्तं नमाम्यहम्। बिभर्ति दण्डदण्डाय पापिनां शुद्धिहेतवे नमामि तं दण्डधरं यः शास्ता सर्वजीविनां विश्वं च कलयत्वेव यः सर्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम्। तपस्वी ब्रह्मनिष्ठो यः संयमी संजितेन्द्रियः जीवानां कर्मफलदं तं यमं प्रणमाम्यहम्। स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम्। यज्जन्म ब्रह्मणोऽर्षेण ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परं ब्रह्म तमीशं प्रणमाम्यहम्। इत्युक्ता सा च सावित्री प्रणनाम यमं मुने यमस्तां शक्तिभजनं कर्मपाकमुवाचः। इदं यमष्टकं नित्यं प्रातरुत्थाय यः पठेत् यमातस्य भयं नास्ति सर्वपापात् प्रमुच्यते। महापापी यदि पठेत् नित्यं भक्तिसमन्वितः यमः करोति संशुद्धं कायव्यूहेन निश्चितम्। अथ श्री नरकोत्तारणस्तोत्रम्। ॐ नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। नारायणं जगद्बीजं पुराणं पुरुषोत्तमं परिपृच्छति धर्मात्मा पाण्डुपुत्रो युधिष्ठिरः। श्रीयुधिष्ठिर उवाच किं जपन् पुरुषो मुञ्चे यं लोकैकशासनात् तन्मे कथय तत्त्वेन भक्तस्य तव केशव। श्रीभगवानुवाच शृणुराजन्महाबाहो धर्मात्मन् पाण्डुनन्दन अहं ते कथयिष्यामि नरकोत्तारणं महत्। ओंकारात्मन्नमस्तेस्तु ऋग्यजुःसामरूपिणे यज्ञात्मने नमस्तेस्तु सर्वशास्त्रात्मने नमः। भूतभव्यजगन्नाथ सर्वभूतजगत्पते नमस्ते सर्वलोकेश महापुरुषपूर्वज। नमो मत्स्याय कूर्माय मूलप्रकृतये नमः। नमो यज्ञवराहाय नरसिंहाय वै नमः। त्रिविक्रमाय रामाय वैकुण्ठाय नराय च नमस्ते स्वमुखायापि
कूटस्थायाक्षराय च अनन्तायाच्युतायापि जामदग्न्याय वै नमः मधुकैटभनाशाय शङ्कराय नमो नमः रामाय विश्वरूपाय वासुदेवाय वै नमः पीताम्बराय देवाय युगवर्णाय वै नमः स्थित्युत्पत्तिविनाशानां हेतुरूपाय वै नमः ब्रह्मणे वायुरूपाय रुद्ररूपाय वै नमः धनदेशस्वरूपाय मोक्षरूपाय वै नमः सोमाय सूर्यरूपाय हविर्गन्धाय वै नमः परमेश्वररूपाय नमः श्रीवत्सधारिणे बिभ्रत्सरस्वतीं वक्रे सर्वज्ञोऽसि नमोऽस्तु ते लक्ष्मीप्रियाय देवाय यतसि श्यामरूपिणे प्रसीद मम दीनस्य भक्तियुक्तस्य माधव रौरवानरकाद्योरात् पाहि मां गरुडध्वज असिपत्रवनात् पाहिं शङ्खचक्रगदाधर कुम्भिपाकान्महादेव पाहि मां शरणागतम् अविचेहकालसूत्राच्च पाहि मां दुःखनाशनम् शुच्यागारादम्बरीषा पाहि मां मधुसूदन अश्रिकेशास्थिवाहिन्या वैतरण्याश्चतुर्भुज पाहि मां कर्मसाक्षि त्वं शरणागतवत्सल इच्छुपीडनकैर्यन्त्रे पीड्यन्ते यत्र मानवाः देशात्मा जगन्नाथ पाहि मां भक्तवत्सल तप्तवालुकदेशश्च सल्मल्यायामवल्लितः तदृशात् पुण्डरीकाक्ष पाहि मां करुणानिधे क्रकचर्यत्र पाट्यन्ते मानुषा देवदारुतः तेभ्योऽपि रक्ष मां हंस शरणागतवत्सल सारमेयश्च खाद्यन्ते यामे वर्त्यनिमानवः महाभायत्प्रभो तस्मात् केशव क्लेशनाशन अन्ये च नरकाघोरा यमलोके प्रतिष्ठिताः तेभ्योऽपि रक्ष मां हंस नमस्तेस्तु सहस्रशः तिर्यग्योनिगतस्यापि भक्तिर्मे तव केशव अचला स्याद्यथा कृष्ण तथा कुरु वरप्रद बहुबाहुरुपादस्त्वं बहुकर्णाक्षिशिर्वशान् सर्वतो रक्ष मां हंस सर्वात्मन् सर्वतोमुख नमस्ते देवदेवेश यथा पाश्चखिलं जगत् स्थितो तथा समस्तेभ्यो दोषेभ्यो मां समुद्भरः कृष्णाच्युतं हृषीकेश सर्वभूतेश केशव महात्मन् पाहि मां भक्तं वासुदेव नमोऽस्तु ते इति स्तवन्नरो राजन् सदा नारायणं प्रभुं यमलोकं न पश्येच्च नरकं च कुतः पुनः स्मरन्नपि सदा मर्त्यः शृण्वन्नपि युधिष्ठिरः महापातकजैर्घोरे मुच्यते सर्वकिल्बिषैः आयुरारोग्यमैश्वर्यं श्रियं मेधां तथा बलं प्राप्नोति च पठन्नित्यं तद्विशोः परमं पदम् भयकान्तारदुर्गेषु तथा संसारसागरात् सत्यं सन्तरते मर्त्यः स्तवस्याप्यनुकीर्तनात् अन्ते सायुज्यमाप्नोति तद्विशोः परमं पदम् ऋषिपुत्र उवाच त्वं धाता च विधाता च
श्राद्धे चैव हि दृश्यसे। पितॄणां परमो देवः चतुष्पाद नमोऽस्तु ते। कालज्ञश्च कृतज्ञश्च सत्यवादी दृढव्रतः। प्रेतनाथ महाभाग धर्मराज नमोऽस्तु ते। कर्तारायिता चैव भूतभव्यभवत्प्रभो। पावको मोहनश्चैव संक्षेपो विस्तरस्तथा। दण्डपाणे विरूपाक्ष पाशहस्त नमोऽस्तु ते। आदित्यसदृशाकार सर्वजीवहर प्रभो। कृष्णवर्णदुराधर्ष तैलरूप नमोऽस्तु ते। मार्तण्डसदृश श्रीमान् मार्तण्डसमतेजसा। हव्यकव्यवः त्वं हि प्रभविष्णो नमोऽस्तु ते। पापहन्ता व्रती श्राद्धे नित्ययुक्तो महातपः। एकदृग्बहुदृग् भूत्वा कालमृत्यो नमोऽस्तु ते। क्वचिदण्डे क्वचिमुण्डे क्वचित् कालो दुरासदः। क्वचित् बालः क्वचित् वृद्धः क्वचित् रौद्र नमोऽस्तु ते। त्वया विराजितो लोकः शासता धर्महेतनु। प्रत्यक्षं दृश्यते देव त्वदीना न च सिध्यते। देवानां परमं दैव तपसां परमं तपः। जपानां परमं जप्यं त्वक्तः चान्यो न दृश्यते। ऋषयो वा ततः क्रुद्ध्वा हतबन्धुसुहृज्जनः। पतिव्रतास्तु या नार्यो दुःखिता तपसि स्थिता। नक्त्वा सक्ता इह स्थानात् पातनाय कदाचन। तस्मान्त्वं सर्वदेवेषु एको धर्मभूताम्बरः। कृतज्ञः सत्यवादी च सर्वभूतहिते रतः। इति यमस्तोत्रम्। अथ श्री यमाष्टकम्। सावित्री उवाच तपसा धर्ममाराध्य पुष्करे भास्करः पुरा। धर्मं सूर्यसुतं प्राप धर्मराजं नमाम्यहम्। समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः। अतो यन्नाम समनम् इतिं तं प्रणमाम्यहम्। येतान्तश्च कृतो विश्वे सर्वेषां जीविनां परं। कामानुरूपं कालेनं तं कृतान्तं नमाम्यहम्। बिभर्ति दण्डदण्डाय पापिनां शुद्धिहेतवे। नमामि तं दण्डधरं यः शास्ता सर्वजीविनां। विश्वं च कलयत्वेव यः सर्वेषु च सन्ततम्। अतीव दुर्निवार्यञ्च तं कालं प्रणमाम्यहम्। तपस्वी ब्रह्मनिष्ठो यः संयमी सञ्जितेन्द्रियः। जीवानां कर्मफलदं तं यमं प्रणमाम्यहम्। स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत्। पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम्। यज्जन्म ब्रह्मणोऽर्षेण ज्वलन्तं ब्रह्म तेजसा। यो ध्यायति परं ब्रह्म तमीशं प्रणमाम्यहम्। इत्युक्ता सा च सावित्री प्रणनाम यमं मुने। यमस्तां शक्तिभजनं कर्मपाकमुवाचः। इदं यमष्टकं नित्यं प्रातरुत्थाय यः पठेत्। यमातस्य भयं नास्ति सर्वपापात् प्रमुच्यते। महापापी यदि पठेत् नित्यं भक्तिसमन्वितः। यमः करोति संशुद्धं कायव्यूहेन निश्चितम्। अथ श्री नरकोत्तारणस्तोत्रम्। ॐ नारायणं नमस्कृत्य नरं चैव नरोत्तमं
देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। नारायणं जगद्बीजं पुराणं पुरुषोत्तमं परिपृच्छते धर्मात्मा पाण्डुपुत्रो युधिष्ठिरः। श्रीयुधिष्ठिर उवाच किं जपन् पुरुषो मुञ्चे यं लोकैकशासनात् तन्मे कथय तत्त्वेन भक्तस्य तव केशव। श्रीभगवानुवाच शृणुराजन्महाबाहो धर्मात्मन् पाण्डुनन्दन अहं ते कथयिष्यामि नरकोत्तारणं महत्। ओंकारात्मन्नमस्तेस्तु ऋग्यजुःसामरूपिणे यज्ञात्मने नमस्तेस्तु सर्वशास्त्रात्मने नमः। भूतभव्यजगन्नाथ सर्वभूतजगत्पते नमस्ते सर्वलोकेश महापुरुषपूर्वज। नमो मत्स्याय कूर्माय मूलप्रकृतये नमः। नमो यज्ञवराहाय नरसिंहाय वै नमः। त्रिविक्रमाय रामाय वैकुण्ठाय नराय च नमस्ते स्वमुखायापि कूटस्थायाक्षराय च अनन्तायाच्युतायापि जामदग्न्याय वै नमः। मधुकैटभनाशाय शङ्कराय नमो नमः। रामाय विश्वरूपाय वासुदेवाय वै नमः। पीताम्बराय देवाय युगवर्णाय वै नमः। स्थित्युत्पत्तिविनाशानां हेतुरूपाय वै नमः। ब्रह्मणे वायुरूपाय रुद्ररूपाय वै नमः। धनदेशस्वरूपाय मोक्षरूपाय वै नमः। सोमाय सूर्यरूपाय हविर्गन्धाय वै नमः। परमेश्वररूपाय नमः। श्रीवत्सधारिणे बिभ्रत्सरस्वतीं वक्रे सर्वज्ञोऽसि नमोऽस्तु ते। लक्ष्मीप्रियाय देवाय ह्यतसि श्यामरूपिणे प्रसीद मम दीनस्य भक्तियुक्तस्य माधव। रौरवानरकाद्योरात् पाहि मां गरुडध्वज। असिपत्रवनात् पाहि शङ्खचक्रगदाधर। कुम्भिपाकान्महादेव पाहि मां शरणागतम्। अविचेहकालसूत्राच्च पाहि मां दुःखनाशनम्। शुच्यागारादम्बरीशा पाहि मां मधुसूदन। अश्रिकेशास्थिवाहिन्या वैतरण्याश्चतुर्भुज पाहि मां कर्मसाक्षि त्वं शरणागतवत्सल। इच्छुपीडनकैर्यन्त्रे पीड्यन्ते यत्र मानवाः। देशात्मा जगन्नाथ पाहि मां भक्तवत्सल। तप्तवालुकदेशश्च सल्मल्यायामवल्लितः तदृशात् पुण्डरीकाक्ष पाहि मां करुणानिधे। क्रकचर्यत्र पाट्यन्ते मानुषा देवदारुतः तेभ्योऽपि रक्ष मां हंस शरणागतवत्सल। सारमेयश्च खाद्यन्ते यामे वर्त्यनिमानवः। महाभायत्प्रभो तस्मात् केशव क्लेशनाशन। अन्ये च नरकाघोरा यमलोके प्रतिष्ठिताः तेभ्योऽपि रक्ष मां हंस नमस्तेस्तु सहस्रशः। तिर्यग्योनिगतस्यापि भक्तिर्मे तव केशव। अचला स्याद्यथा कृष्ण तथा कुरु वरप्रद। बहुबाहुरुपादस्त्वं बहुकर्णाक्षिशिर्वशान्
सर्वतो रक्ष मां हंस सर्वात्मन् सर्वतोमुख नमस्ते देवदेवेश यथा पाश्चखिलं जगत् स्थितो तथा समस्तेभ्यो दोषेभ्यो मां समुद्भरः कृष्णाच्युतं हृषीकेश सर्वभूतेश केशव महात्मन् पाहि मां भक्तं वासुदेव नमोऽस्तु ते इति स्तवन्नरो राजन् सदा नारायणं प्रभुं यमलोकं न पश्येच्च नरकं च कुतः पुनः स्मरन्नपि सदा मर्त्यः शृण्वन्नपि युधिष्ठिरः महापातकजैर्घोरे मुच्यते सर्वकिल्बिषैः आयुरारोग्यमैश्वर्यं श्रियं मेधां तथा बलं प्राप्नोति च पठन्नित्यं तद्विशुः परमं पदम् भयकान्तारदुर्गेषु तथा संसारसागरात् सत्यं सन्तरते मर्त्यः स्तवस्याप्यनुकीर्तनात् अन्ते सायुज्यमाप्नोति तद्विशुः परमं पदम् ऋषिपुत्र उवाच त्वं धाता च विधाता च श्राद्धे चैव हि दृश्यसे पितॄणां परमो देवः चतुष्पादनमोऽस्तु ते कालज्ञश्च कृतज्ञश्च सत्यवादी दृढव्रतः प्रेतनाथ महाभाग धर्मराज नमोऽस्तु ते कर्तारायिता चैव भूतभव्यभवत्प्रभो पावको मोहनश्चैव संक्षेपो विस्तरस्तथा दण्डपाणे विरूपाक्ष पाशहस्त नमोऽस्तु ते आदित्यसदृशाकार सर्वजीवहर प्रभो कृष्णवर्णदुराधर्ष तैलरूप नमोऽस्तु ते मार्तण्डसदृश श्रीमान् मार्तण्डसमतेजसा हव्यकव्यवः त्वं हि प्रभविष्णो नमोऽस्तु ते पापहन्ता व्रती श्राद्धे नित्ययुक्तो महातपः एकदृग्बहुदृग् भूत्वा कालमृत्यो नमोऽस्तु ते क्वचिदण्डे क्वचिमुण्डे क्वचित् कालो दुरासदः क्वचित् बालः क्वचित् वृद्धः क्वचित् रौद्र नमोऽस्तु ते त्वया विराजितो लोकः शासता धर्महेतनु प्रत्यक्षं दृश्यते देव त्वदीना न च सिद्ध्यते देवानां परमं दैव तपसां परमं तपः जपानां परमं जप्यं त्वक्तः चान्यो न दृश्यते ऋषयो वा ततः क्रुद्ध्वा हतबन्धुसुहृज्जनः पतिव्रतास्तु या नार्यो दुःखिता तपसि स्थिता नक्त्वा सक्ता इह स्थानात् पातनाय कदाचन तस्मान् त्वं सर्वदेवेषु एको धर्मभूताम्बरः कृतज्ञः सत्यवादी च सर्वभूतहिते रतः इति यमस्तोत्रम् अथ श्री यमाष्टकम् सावित्री उवाच तपसा धर्ममाराध्य पुष्करे भास्करः पुरा धर्मं सूर्यसुतं प्राप धर्मराजं नमाम्यहं समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः अतो यन्नाम समनम् इतिं तं प्रणमाम्यहं येतान्तश्च कृतो विश्वे सर्वेषां जीविनां परं कामानुरूपं कालेनं तं कृतान्तं नमाम्यहं बिभर्ति दण्डदण्डाय पापिनां शुद्धिहेतवे नमामि तं दण्डधरं यः शास्ता सर्वजीविनां विश्वं च कलयत्वेव
यः सर्वेषु च सन्ततम् अतीव दुर्निवार्यञ्च तं कालं प्रणमाम्यहम् तपस्वी ब्रह्मनिष्ठो यः संयमी संजितेन्द्रियः जीवानां कर्मफलदं तं यमं प्रणमाम्यहम् स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापिनां क्लेशदो यस्तं पुण्यमित्रं नमाम्यहम् यज्जन्म ब्रह्मणोऽर्षेण ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परं ब्रह्म तमीशं प्रणमाम्यहम् इत्युक्ता सा च सावित्री प्रणनाम यमं मुने यमस्तां शक्तिभजनं कर्मपाकमुवाचः इदं यमष्टकं नित्यं प्रातरुत्थाय यः पठेत् यमातस्य भयं नास्ति सर्वपापात् प्रमुच्यते महापापी यदि पठेत् नित्यं भक्तिसमन्वितः यमः करोति संशुद्धं कायव्यूहेन निश्चितम्। अथ श्री नरकोत्तारणस्तोत्रम्। ॐ नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। नारायणं जगद्बीजं पुराणं पुरुषोत्तमं परिपृच्छति धर्मात्मा पाण्डुपुत्रो युधिष्ठिरः। श्रीयुधिष्ठिर उवाच किं जपन् पुरुषो मुञ्चे यं लोकैकशासनात् तन्मे कथय तत्त्वेन भक्तस्य तव केशव। श्रीभगवानुवाच शृणुराजन् महाबाहो धर्मात्मन् पाण्डुनन्दन अहं ते कथयिष्यामि नरकोत्तारणं महत्। ओंकारात्मन्नमस्तेस्तु ऋग्यजुःसामरूपिणे यज्ञात्मने नमस्तेस्तु सर्वशास्त्रात्मने नमः। भूतभव्यजगन्नाथ सर्वभूतजगत्पते नमस्ते सर्वलोकेश महापुरुषपूर्वज। नमो मत्स्याय कूर्माय मूलप्रकृतये नमः। नमो यज्ञवराहाय नरसिंहाय वै नमः। त्रिविक्रमाय रामाय वैकुण्ठाय नराय च नमस्ते स्वमुखायापि कूटस्थायाक्षराय च अनन्तायाच्युतायापि जामदग्न्याय वै नमः। मधुकैटभनाशाय शङ्कराय नमो नमः। रामाय विश्वरूपाय वासुदेवाय वै नमः। पीताम्बराय देवाय युगवर्णाय वै नमः। स्थित्युत्पत्तिविनाशानां हेतुरूपाय वै नमः। ब्रह्मणे वायुरूपाय रुद्ररूपाय वै नमः। धनदेशस्वरूपाय मोक्षरूपाय वै नमः। सोमाय सूर्यरूपाय हविर्गन्धाय वै नमः। परमेश्वररूपाय नमः। श्रीवत्सधारिणे बिभ्रत्सरस्वतीं वक्रे सर्वज्ञोऽसि नमोऽस्तु ते। लक्ष्मीप्रियाय देवाय यतसि श्यामरूपिणे प्रसीद मम दीनस्य भक्तियुक्तस्य माधव। रौरवानरकाद्योरात् पाहि मां गरुडध्वज। असिपत्रवनात् पाहिं शङ्खचक्रगदाधर। कुम्भिपाकान्महादेव पाहि मां शरणागतम्। अविचेहकालसूत्राच्च पाहि मां दुःखनाशनम्। शुच्यागारादं वरीषा
पाहि मां मधुसूदन अश्रिकेशास्थिवाहिन्या वैतरण्याश्चतुर्भुज पाहि मां कर्मसाक्षी त्वं शरणागतवत्सल इच्छुपीडनकैर्यन्त्रे पीड्यन्ते यत्र मानवाः देशात्मा जगन्नाथ पाहि मां भक्तवत्सल तप्तवालुकदेशश्च सल्मल्यायामवल्लितः तदृशात् पुण्डरीकाक्ष पाहि मां करुणानिधे क्रकचर्यत्र पाट्यन्ते मानुषा देवदारुतः तेभ्योऽपि रक्ष मां हंस शरणागतवत्सल सारमेयश्च खाद्यन्ते यामे वर्त्यनिमानवः महाभायत्प्रभो तस्मात् केशव क्लेशनाशन अन्ये च नरकाघोरा यमलोके प्रतिष्ठिताः तेभ्योऽपि रक्ष मां हंस नमस्तेस्तु सहस्रशः तिर्यग्योनिगतस्यापि भक्तिर्मे तव केशव अचला स्याद्यथा कृष्ण तथा कुरु वरप्रद बहुबाहुरुपादस्त्वं बहुकर्णाक्षिशिर्वशान् सर्वतो रक्ष मां हंस सर्वात्मन् सर्वतोमुख नमस्ते देवदेवेश यथा पाश्चखिलं जगत् स्थितो तथा समस्तेभ्यो दोषेभ्यो मां समुद्भरः कृष्णाच्युतं हृषीकेश सर्वभूतेश केशव महात्मन् पाहि मां भक्तं वासुदेव नमोऽस्तु ते इति स्तवन्नरो राजन् सदा नारायणं प्रभुं यमलोकं न पश्येच्च नरकं च कुतः पुनः स्मरन्नपि सदा मर्त्यः शृण्वन्नपि युधिष्ठिरः महापातकजैर्घोरे मुच्यते सर्वकिल्बिषैः आयुरारोग्यमैश्वर्यं श्रियं मेधां तथा बलं प्राप्नोति च पठन्नित्यं तद्विशुः परमं पदम् भयकान्तारदुर्गेषु तथा संसारसागरात् सत्यं सन्तरते मर्त्यः स्तवस्याप्यनुकीर्तनात् अन्ते सायुज्यमाप्नोति तद्विशुः परमं पदम्।